ॐ श्रीदक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। श्रीकैलासनिवासाय बालशीतांशुमौलये मुनिभिः सेव्यमानाय दक्षिणामूर्तये नमः। सर्वज्ञाय त्रिनेत्राय शङ्कराय कपर्दिने गङ्गाधराय शर्वाय दक्षिणामूर्तये नमः। प्रविलम्बितरुक्माभ जटामण्डलधारिणे मुक्तायज्ञोपवीताय दक्षिणामूर्तये नमः। विन्यस्तसव्यगुल्फाय दक्षिणोरुपदेशके नासाग्रन्यस्तनेत्राय दक्षिणामूर्तये नमः। स्निग्धकल्माषकर्षाय कारुण्यामृतसिन्धवे स्मृतिमात्राघनाशाय दक्षिणामूर्तये नमः। कलशं चाक्षमालां च ज्ञानमुद्रां च पुस्तकं करैश्चतुर्भिर्दधते दक्षिणामूर्तये नमः। चिद्घनाय महेशाय।